श्रीगणेशाय नमः। अथ श्री शनैश्चरस्तवराजः। नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम्। शिरो मे भास्करिः पातो भालं छायासुतोऽवतो कोटराक्षो दृशो पातो शिखे कण्ठनिभश्रुते। घ्राणं मे भीषणः पातो मुखं बलिमुखोऽवतो स्कन्धौ संवर्तकः पातो भुजौ मे भयदोऽवतो। शौरिर्मे हृदयं पातो नाभिं शनैश्चरोऽवतो ग्रहराजः कटिं पातो सर्वतो रविनन्दनः। पादौ मन्दगतिः पातो कृष्णः पात्वखिलं वपुः रक्षामेतां पठेन्नित्यं शौर्यैर्नाम बलैर्युताम्। सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः। शुष्कोदरो विशालाक्षो दुरनिरीक्ष्यो विभीषणः शिखे कण्ठनिभो नीलश्छाया हृदयनन्दनः। कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः। नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः। ग्रहराजः कराली च सूर्यपुत्रो रविः शशिः कुजो बुधौ गुरुः काव्यो भानुजः सिंहिकासुतः। केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशे मरुत्कुबेरश्च ईशानः सुर आत्मभुः। विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालिता राज्यभुक् राज्यदायकः। छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः। तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः। स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः। आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशे तिथे प्रियः। तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभो। शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर्नीलाञ्जनचयच्छविः। सर्वरोगहरो देवः सिद्धो देवगणस्तुतः। अष्टोत्तरशतं नाम्नां
सौरेच्छायासु तस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यन्ति ध्रुवम् कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यते जन्मलग्नेर्स्थिरवापि गोचरे क्रूरराशिगे दशासु च गते सौरो तदा स्तवमिमं पठेत् पूजयेत्यः शनिं भक्त्या शमीपुष्पाक्षताम्बरः विधाय लोहप्रतिमां नरो दुःखात् विमोच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यते भीतो भयात् विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगात् विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य प्रार्थस्य प्रत्यक्षो भूतशनैश्चरः दत्त्वा राज्ञे वरः कामं शनैश्चान्तर्दधे तदा नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकार स्तवमुत्तमम् शिरो मे भास्करिः पातो भालं छायासुतो कोटराक्षो दृशो पातो शिखी कण्ठनिभश्रुते घ्राणं मे भीषणः पातो मुखं बलिमुखोऽवतो स्कन्धौ संवर्तकः पातो भुजौ मे भयदोऽवतो सौरिर्मे हृदयं पातो नाभिं शनैश्चरोऽवतो ग्रहराजः कटिं पातो सर्वतो रविनन्दनः पादौ मन्दगतिः पातो कृष्णः पात्वखिलं वपुः रक्षामेतां पठेन्नित्यं सौरैर्नाम बलैर्युताम् सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्ष्यो दुरनिरीक्ष्यो विभीषणः शिखे कण्ठनिभो नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशिः कुजो बुधौ गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशे मरुत्कुबेरश्च ईशानः सुर आत्मभुः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालिता राज्यभुक् राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्म विधाता च
सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदोरभिनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशे तिथे प्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभो शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर्नीलाञ्जनचयच्छवेः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छायासु तस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यन्ति ध्रुवम् कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यते जन्मलग्नेर्स्थिरवापि गोचरे क्रूरराशिगे दशासु च गते सौरो तदा स्तवमिमं पठेत् पूजयेत्यः शनिं भक्त्या शमीपुष्पाक्षताम्बरः विधाय लोहप्रतिमां नरो दुःखात् विमोच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यते भीतो भयात् विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगात् विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य प्रार्थस्य प्रत्यक्षो भूतशनैश्चरः दत्त्वा राज्ञे वरः कामं शनैश्चान्तर्दधे तदा नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम् शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखी कण्ठनिभश्रुते घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतोरभिनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठेन्नित्यं शौर्यैर्नाम बलैर्युताम् सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुरनिरीक्ष्यो विभीषणः शिखे कण्ठनिभो नीलश्च
छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशिः कुजो बुधौ गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशे मरुत्कुबेरश्च ईशानः सुर आत्मभुः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालिता राज्यभुग्राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशे तिथे प्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभो शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर्नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छायासुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यन्ति ध्रुवम् कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यते जन्मलग्नेर्स्थिरवापि गोचरे क्रूरराशिगे दशासु च गते सौरो तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमीपुष्पाक्षताम्बरः विधाय लोहप्रतिमां नरो दुःखात् विमोच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यते भीतो भयात् विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगात् विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य प्रार्थस्य प्रत्यक्षो भूतशनैश्चरः दत्त्वा राज्ञे वरः कामं शनैश्चान्तर्दधे तदा नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकार स्तवमुत्तमम्
शिरो मे भास्करिः पातो भालं छायासुतोऽवतो कोटराक्षो दृशो पातो शिखे कण्ठनिभश्रुते घ्राणं मे भीषणः पातो मुखं बलिमुखोऽवतो स्कन्धौ संवर्तकः पातो भुजौ मे भयदोऽवतो सौरिर्मे हृदयं पातो नाभिं शनैश्चरोऽवतो ग्रहराजः कटिं पातो सर्वतोरभिनन्दनः पादौ मन्दगतिः पातो कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठेन्नित्यं शौर्यैर्नाम बलैर्युताम् सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभसनिः शुष्कोदरो विशालाक्षो दुरनिरीक्ष्यो विभीषणः शिखे कण्ठनिभो नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशिः कुजो बुधौ गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशे मरुत्कुबेरश्च ईशानः सुर आत्मभुः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालिता राज्यभुक् राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदोरभिनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशे तिथे प्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभो शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर्नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां शौरेच्छायासुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यन्ति ध्रुवम् कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यते जन्मलग्नेर्स्थिरवापि गोचरे क्रूरराशिगे
दशासु च गते शौरो तदास्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमीपुष्पाक्षताम्बरः विधाय लोहप्रतिमां नरो दुःखात् विमोच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यते भीतो भयात् विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगात् विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य प्रार्थस्य प्रत्यक्षो भूतशनैश्चरः दत्त्वा राज्ञे वरः कामं शनैश्चान्तर्दधे तदा नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम् शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखी कण्ठनिभश्रुते घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठेन्नित्यं शौर्यैर्नाम बलैर्युताम् सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुरनिरीक्ष्यो विभीषणः शिखे कण्ठनिभो नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशिः कुजो बुधौ गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशे मरुत्कुबेरश्च ईशानः सुर आत्मभुः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालिता राज्यभुक् राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः
कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशे तिथि प्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभो शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर्नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छायासु तस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यन्ति ध्रुवम् कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यते जन्मलग्नेर्स्थिरवापि गोचरे क्रूरराशिगे दशासु च गते सौरो तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमीपुष्पाक्षताम्बरः विधाय लोहप्रतिमां नरो दुःखात् विमोच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यते भीतो भयात् विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगात् विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य प्रार्थस्य प्रत्यक्षो भूतशनैश्चरः दत्त्वा राज्ञे वरः कामं शनैश्चान्तर्दधे तदा